നമസ്തേ പ്രിയ പ്രേക്ഷകാः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी आगोलतले वर्धितयुद्धसाहचर्ये सति सुरक्षार्थं प्रतिरोधमेखलां दृढीकर्तुं भारतराष्ट्रं बृहत् पद्धतिः आविष्कुर्वन्ति। भारतराष्ट्रस्य च तद्देशीयानि सैनिकव्यूहानि एव क्रेतुम् आसूत्रणं कुर्वन्ति। मा किं 20,000 कोटि रूप्यकाणां मूल्यवर्तीनि सैनिकव्यूहानि एव गृह्णान्ति। पद्धत्याः चर्चाः अन्तिमघट्टे एव। वस्तूनाम् आदेशपश्चात् 18 मासात् प्रभृति 24 मासाभ्यन्तरे येषां वितरणानि पूर्तीकरिष्यन्ति इति ज्ञायते। सैनिकव्यूहसङ्घटना अध्यक्षः श्री स्मिथ षा महोदयः एव पद्धत्याः विशदांशान् न्यवेदयत्। अतीतवर्षे भारत पाकिस्तान राष्ट्रयोः मिथः सञ्जाते आहवे उभयराष्ट्रे सैनिकव्यूहानि विन्यसितानि आसन्। अधुना शक्तियुक्तानि कार्यक्षमतायुक्तानि च सैनिकव्यूहानां साहाय्येन बृहद्रूपेण प्रतिरोधं कर्तुं शक्यते इति सैनिकनेतृत्वं वदति। प्रकृति सौहार्द नगर परिस्थिति गतागत संविधाने भारतराष्ट्रस्य नवं दिशाबोधं प्रदातारं कोच्चिन् जलमेट्रो गतागतं सत्वरमेव पुरोगच्छति। आरभ्य 3 वर्षाणाम् आभ्यन्तरे एव 70 लक्षं यात्रिकाः जलमेट्रोद्वारा प्रयाणम् अकुर्वन्। स्थलमार्गेण सञ्जातात् यात्रा सम्मर्दात् सवेगं लक्ष्यस्थानेषु गमनागमनं कर्तुं जनाः प्रभवाः भवेयुः इत्येव जलमार्गस्य विशेषता। वैपुल्यस्य वैविध्यकरणस्य च भागभाक्त्वे नूतन 4 निस्थानानि विभावनं कुर्वन्ति च। एर्णाकुळम्, इडक्कोच्चि, तोप्पुम्पेडि, कडमक्कुडि प्रभृतिषु स्थानेषु नूतन 9 निस्थानानि आगच्छन्ति। एकवर्षाभ्यन्तरे येषां निर्माणप्रवर्तनानि पूर्तीकरिष्यन्ति इति जलमेट्रो अधिकारिणः प्रवदन्ति। धन्यवादः।